ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। ॐ श्रीमात्रे नमः। ॐ शन्नो मित्रस्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्तिः शान्तिः शान्तिः। शिक्षां व्याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्तानः युत्तक्तः शिक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवर्चसम् अदातः सगुंहिताया उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मं तामहासगुंहिता इत्याचक्षते। अताधिलोकं पृथिवीपूर्वरूपं द्यौरुत्तररूपम् आकाशः सन्धिः वायुस्सन्धानम् इत्यधिलोकम् अदाधिज्योतिषम् अग्निः पूर्वरूपम् आदित्य उत्तररूपम् आपः सन्धिः वैद्युतः सन्धानम् इत्यधिज्योतिषम् अधाधिविद्यम् आचार्यपूर्वरूपम् अन्तेवास्युत्तररूपम् विद्यासन्धिः प्रवचनगुं सन्धानम् इत्यधिविद्यम् अदाधिप्रजम् मातापूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगुं सन्धानम् इत्यधिप्रजम् अदाध्यात्मम् अधराहनुपूर्वरूपम् उत्तराहनुरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इतीमामहासगुंहिताः य एवमेतामहासगुंहिता व्याख्याता वेद सन्धीयते प्रजया पशुभिः ब्रह्मवच्चसेनान्नाद्येन सुवर्गेण लोकेन यश्चन्दसामृषभो विश्वरूपः छन्दोभ्योऽध्यमृताः सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवदारणो भूयासं शरीरं मे विशर्षणं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवं ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय आवहन्ति वितन्वानां कुर्वाणा क्षीरमात्मनः वासागुंसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह लोमसां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा यशो जनेशानि स्वाहा श्रेयान्वस्य सोऽसानि स्वाहा तन्त्वा भगप्रविशानि स्वाहा समाभगप्रविश स्वाहा तस्मिन् सहस्रशाखे निबगाहं त्वयि मृजे स्वाहा
यदा भप्रवतायन्ति यदा मासा अहर्जरम् एवं मां ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमाबाहि प्रमापद्यस्व भूर्भुवः सुवरिति वा एतास्त्रिस्रो व्याहृतयः तासामुहस्मैताञ्चतुर्दीं माहाचमस्य प्रवेदयते मह इति तद्ब्रह्म स आत्मा अङ्गान्यन्या देवताः भूरिति वा अयं लोकः भुव इत्यन्तरिक्षं सुवरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगुंसि महीयन्ते भूरिति वा रुचः भुव इति सामानि सुवरिति यजोगुंसि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुवरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते तावा एताश्चतस्रश्चतुर्दां चतस्रश्चतस्रो व्याहृतयः तायो वेदा स वेदब्रह्मा सर्वेऽस्मै देवा बलिमावहन्ति स एषोऽन्तरहृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एषस्तनयवावलम्बते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते व्यपोह्य शीर्षकपाले भूरित्यग्नौ प्रतितिष्ठति भुव इति वायो सुवरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वाराज्यम् आप्नोति मनसस्पतिं वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्मा सत्यात्मप्राणारामं मन आनन्दं शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्व पृथिव्यन्तरिक्षं द्यौर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अदाध्यात्मं प्राणो व्यानोपानवुदानः समानः चक्षुश्रोत्रं मनो वाक्त्वको चर्ममागुं सग्स्नावास्तिमज्जाम् एतदधिविदाय ऋषिरवोचतु पाङ्क्तं वा यदगुं सर्वं पाङ्क्तेनैव पाङ्क्तग्गस्पृणोतीति ओमिति ब्रह्मा ओमितीदगुं सर्वम् ओमित्येतदनुकृतिः श्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओगुं सोमतिशस्त्राणि सगुंसन्ति ओमित्यद्वर्युप्रतिगरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणप्रवक्ष्यन्नाह ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति ऋतञ्च स्वाध्यायप्रवचने च सत्यञ्च स्वाध्यायप्रवचने च तपश्च स्वाध्यायप्रवचने च दमश्च स्वाध्यायप्रवचने च शमश्च स्वाध्यायप्रवचने च अग्नयश्च स्वाध्यायप्रवचने च अग्निहोत्रञ्च स्वाध्यायप्रवचने च अतिदयश्च स्वाध्यायप्रवचने च मानुषञ्च स्वाध्यायप्रवचने च प्रजा च स्वाध्यायप्रवचने च प्रजनश्च स्वाध्यायप्रवचने च प्रजातिश्च स्वाध्यायप्रवचने च सत्यमिति सत्यवचाराधीतरः
तप इति तपो नित्यपौरुषिष्टिः तप इति तपो नित्यपौरुषिष्टिः स्वाध्यायप्रवचने ये वेति नाको मौद्गल्यः तद्धि तपः अहं वृक्षस्य रेरिव कीर्तिं पृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनीवस्वमृतमस्मि द्रविणगुंसवर्चसं सुमेधा अमृतोक्षितः इति त्रिशङ्कोर्वेदानुवचनं वेदमनूच्याचार्योऽन्ते वासिनमनुशास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः आचार्याय प्रियं दणमाहृत्य प्रजातन्तुं मा व्यवस्येसीः सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भूत्यैन प्रमदितव्यं स्वाध्यायप्रवचनाभ्यान्न प्रमदितव्यं देवपितृकार्याभ्यान्न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो हितराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि एके चारुमच्रेयागुंसो ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यं श्रद्धया देयम् अश्रद्धया देयं श्रिया देयं ह्रिया देयं भिया देयं संविदा देयम् अद यदि ते कर्मविचिकित्सा वा वृत्तविचिकित्सा वा स्यात् ये तत्र ब्राह्मणाः सम्मरिषिणः युक्ता आयुक्ताः अलोक्षाधर्मकामा स्युः यदा ते तत्र वर्तेरन् तदा तत्र वर्तेताः अदाभ्याख्यातेषु ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलोक्षाधर्मकामा स्युः यदा ते तेषु वर्तेरन् तदा तेषु वर्तेताः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् ॐ शन्नो मित्रस्यं वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावीतुं तद्वक्तारमावीतुम् आवीन्माम् आवीद्वक्तारम् ॐ शान्तिः शान्तिः शान्तिः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ब्रह्मविद्या आप्नोति परं तदेषाभ्युक्ता सत्यं ज्ञानमनन्तं ब्रह्म यो वेदनिहितं गुहायां परमे व्योमन् सोऽश्नुते सर्वान् कामान् सह ब्रह्मणा विपश्चितेति तस्माद्वा ये तस्मादात्मन आकाशः सम्भूतः आकाशाद्वायुः वायोरग्निः अग्निरापः अद्भ्यः पृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः स वा एष पुरुषोऽन्नरसमयः तस्येदमेव शिरः अयं दक्षिणपक्षः अयमुत्तरपक्षः अयमात्मा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति अन्नाद्वै प्रजा प्रजायन्ते
याः काश्च पृथिवीगुःसृताः अदो अन्नेनैव जीवन्ति अदैनदपि यन्त्यन्तः अन्नगुं हि भूतानां ज्येष्ठं तस्मात् सर्वौषधमुच्यते सर्वं वेतेन्नमाप्नुवन्ति येन्नं ब्रह्मोपासते अन्नगुं हि भूतानां ज्येष्ठं तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते जातान्यन्नेन वर्धन्ते अद्यतेत्ति च भूतानि तस्मादन्नं तदच्युत इति तस्माद्वा ये तस्मादन्नरसमयातु अन्योन्तर आत्मा प्राणमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदताम् अन्वयं पुरुषविदः तस्य प्राण एव शिरः व्यानो दक्षिणपक्षः अपान उत्तरपक्षः आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति प्राणं देवा अनुप्राणन्ति मनुष्या पशवश्च ये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव त आयुर्यन्ति ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शारीर आत्मा यः पूर्वस्यां तस्माद्वा ये तस्मात् प्राणमयातु अन्योन्तर आत्मा मनोमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदताम् अन्वयं पुरुषविदः तस्य यजुरेव शिरः ऋग्दक्षिणपक्षः सामोत्तरपक्षः आदेश आत्मा अदर्वाङ्गिरसपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचनेति तस्यैष एव शारीर आत्मा यः पूर्वस्यां तस्माद्वा ये तस्मान्मनोमयातु अन्योन्तर आत्मा विज्ञानमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदताम् अन्वयं पुरुषविदः तस्य श्रद्धैव शिरः ऋतं दक्षिणपक्षः सत्यमुत्तरपक्षः योग आत्मा महःपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति विज्ञानैर्यज्ञं तनुते कर्माणि तनुतेऽपि च विज्ञानं देवाः सर्वे ब्रह्मज्येष्ठमुपासते विज्ञानं ब्रह्म चेद्वेदां तस्माच्चेन्न प्रमाद्यति शरीरे पाप्मनो हित्वा सर्वान् कामान् समुश्नुत इति तस्यैष एव शारीर आत्मा यः पूर्वस्यां तस्माद्वा ये तस्माद्विज्ञानमयातु अन्योन्तर आत्मानन्दमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदताम् अन्वयं पुरुषविदः तस्य प्रियमेव शिरः मोदो दक्षिणपक्षः प्रमोद उत्तरपक्षः आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति असन्नेव स भवति असद्ब्रह्मेति वेद चेतु अस्ति ब्रह्मेति चेद्वेदां सन्तमेनं ततो विदुरिति तस्यैष एव शारीर आत्मा यः पूर्वस्याम् अदातोऽनुप्रश्नाः उता विद्वानमुल्लोकं प्रेत्यां कश्चन गच्छति आहो विद्वानमुल्लोकं प्रेत्यां
चिस्समुस्नुता शोकामयतां बहुस्यां प्रजाययेतीं सतपोतप्यतां सतपस्तप्त्वां युदगुं सर्वमसृजतां यदिदं किञ्चां तत्सृष्ट्वां तदेवानुप्राविशतु तदनुप्रविश्यां सच्चत्यच्छा भवतु निरुक्तं च निलयनं च विज्ञानं च सत्यं च नुतं च सत्यमभवतु यदिदं किञ्चां तत्सत्यमित्याशक्षते तदप्येष श्लोको भवति असद्वा इदमग्र आसीत् ततो वै सदजायतां तदात्मानग्स्वयमकुरुतां तस्मात् सुकृतमुच्यत इति यद्वैतः सुकृतं रसो वैसः रसगह्येवायं लब्ध्वानन्दी भवति को ह्येवान्यात् कप्राण्यात् यदेष आकाश आनन्दो न स्यात् एष ह्येवानन्दयाति यदा ह्येवैष एतस्मिन्नदृश्येनात्म्ये निरुक्ते निलयने भयं प्रतिष्ठां विन्दते अदसो भयं गतो भवति यदा ह्येवैष एतस्मिन्नुदरमन्तरं कुरुते अद तस्य भयं भवति तत्त्वेव भयं विदुषो मन्वानस्यां तदप्येष श्लोको भवति भीषास्माद्वातपवते भीषोदेति सूर्यः भीषास्मादग्निश्चेन्द्रश्च मृत्युर्धावति पञ्चम इति सैषानन्दस्य मीमागुंसा भवति युवा स्याः साधु युवाध्यायकः आशिष्टो दृढिष्टो बलिष्ठः तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् स एको मानुष आनन्दः ते ये शतं मनुष्या आनन्दाः स एको मनुष्यगन्धर्वाणामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतं मनुष्यगन्धर्वाणामानन्दाः स एको देवगन्धर्वाणामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतं देवगन्धर्वाणामानन्दाः स एक पितॄणाञ्चिरलोकलोकानामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतं पितॄणाञ्चिरलोकालोकानामानन्दः स एक आजानजानान् देवानामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतमजानजानान् देवानामानन्दाः स एकः कर्मदेवानां ये कर्मण देवानपि यन्ति श्रोत्रियस्य च कामः तस्य ते ये शतं कर्मदेवानां स एको देवानामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतं देवानामानन्दाः स एक इन्दस्यानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतमिन्दस्यानन्दाः स एको बृहस्पतेरानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतं बृहस्पतेरानन्दाः स एक प्रजापतेरानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतं प्रजापतेरानन्दाः स एको ब्रह्मण आनन्दः श्रोत्रियस्य च कामः तस्य स यश्चायं पुरुषे यश्च सावादित्ये स एकः स य एवं वितु अस्माल्लोकात् प्रेत्याम् एतमन्नमयमात्मानमपसङ्क्रामति एतं प्राणमयमात्मानमपसङ्क्रामति एतं मनोमयमात्मानमपसङ्क्रामति
एतं विज्ञानमयमात्मानमपसङ्क्रामति एतमानन्दमयमात्मानमपसङ्क्रामति तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्च नेति एतगुंहवावनतपति किमहगुं साधुना करवं किमहं पापमकरवमिति स य एवं विद्वानेते आत्मानग्गुस्पृणुते उभेह्येवैष एते आत्मानग्गुस्पृणुते य एवं वेद युत्युपनिषत्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। भृगुर्वैवारुणिः वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तस्मायेतत्प्रोवाच अन्नं प्राणं चक्षुश्रोत्रं मनोवाचमिति तगुंहोवाच यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्वभिसंविशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति स तपोतप्यता स तपस्तप्त्वा अन्नं ब्रह्मेति यजानातु अन्नाद्येव खल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नं प्रयन्त्वभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति स तपोतप्यत स तपस्तप्त्वा प्राणो ब्रह्मेति यजानातु प्राणाद्येव खल्विमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ति प्राणं प्रयन्त्वभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति स तपोतप्यत स तपस्तप्त्वा मनो ब्रह्मेति यजानातु मनसो ह्येव खल्विमानि भूतानि जायन्ते मनसा जातानि जीवन्ति मनःप्रयन्त्वभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति स तपोतप्यत स तपस्तप्त्वा विज्ञानं ब्रह्मेति यजानातु विज्ञानाद्येव खल्विमानि भूतानि जायन्ते विज्ञानेन जातानि जीवन्ति विज्ञानं प्रयन्त्वभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति स तपोतप्यत स तपस्तप्त्वा आनन्दो ब्रह्मेति यजानातु आनन्दाद्येव खल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दं प्रयन्त्वभिसंविशन्तीति सैषा भार्गवीवारुणी विद्या परमे व्योमन् प्रतिष्ठिता स य एवं वेद प्रतितिष्ठति
अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवक्षसेनां महान् कीर्त्याम् अन्नन्ननिन्द्यातु तद्व्रतं प्राणो वा अन्नं शरीरमन्नादं प्राणे शरीरं प्रतिष्ठितं शरीरे प्राणः प्रतिष्ठितः तदेतदन्नमन्ने प्रतिष्ठितं स य एतदन्नमन्ने प्रतिष्ठितं वेद प्रतितिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवक्षसेनां महान् कीर्त्याम् अन्नन्नपरिचक्षीतां तद्व्रतम् आपो वा अन्नं ज्योतिरन्नादम् अप्सुज्योतिप्रतिष्ठितं ज्योतिस्यापप्रतिष्ठिताः तदेतदन्नमन्ने प्रतिष्ठितं स य एतदन्नमन्ने प्रतिष्ठितं वेद प्रतितिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवक्षसेनां महान् कीर्त्याम् अन्नं बहुकुर्वीतां तद्व्रतं पृथिवी वा अन्नम् आकाशोऽन्नादः पृथिव्यामाकाशप्रतिष्ठितः आकाशे पृथिवी प्रतिष्ठिता तदेतदन्नमन्ने प्रतिष्ठितं स य एतदन्नमन्ने प्रतिष्ठितं वेद प्रतितिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवक्षसेनां महान् कीर्त्याम् न कञ्चन वसतौ प्रत्याचक्षीतां तद्व्रतं तस्माद्यया कया च विदया बह्वन्नं प्राप्नुयात् अराध्यस्मा अन्नमित्याचक्षते एतद्वै मुखतोऽन्नगुम्राद्धं मुखतोऽस्मा अन्नगुम्राध्यते एतद्वै मध्यतोऽन्नगुम्राद्धं मध्यतोऽस्मा अन्नगुम्राध्यते एतद्वा अन्ततोऽन्नगुम्राद्धम् अन्ततोऽस्मा अन्नगुम्राध्यते य एवं वेद क्षेम इति वाचीं योगक्षेम इति प्राणापानयोः कर्मेति हस्तयोः गतिरिति पादयोः विमुक्तिरिति पायौ इति मानुषीः समाज्ञाः अधदैवीः तृप्तिरिति वृष्टौ बलमिति विद्युति यश इति पशुषु ज्योतिरिति नक्षत्रेषु प्रजातिरमृतमानन्दयुत्युपस्ते सर्वमित्याकाशे तत्प्रतिष्ठेत्युपासीता प्रतिष्ठावान् भवति तन्महयुत्युपासीता महान् भवति तन्मनयुत्युपासीता मानवान् भवति तन्नमयुत्युपासीता नम्यन्ते एस्मै कामाः तद्ब्रह्मेत्युपासीता ब्रह्मवान् भवति तद्ब्रह्मणः परिमरयुत्युपासीता पर्येनं म्रियन्ते द्विषन्तः सपत्नाः पर्ये प्रिया आभ्रातृव्याः स यश्चायं पुरुषे यश्च सावादित्ये यश्चासावादित्ये स एकः स य एकं वितो अस्माल्लोकात् प्रेत्याम् एतमन्नमयमात्मानमुपसङ्क्रम्याम् एतं प्राणमयमात्मानमुपसङ्क्रम्याम् एतं मनोमयमात्मानमुपसङ्क्रम्याम् एतं विज्ञानमयमात्मानमुपसङ्क्रम्याम् एतमानन्दमयमात्मानमुपसङ्क्रम्याम् इमान् लोकान् कामान्निकामरूप्यनुसञ्चरन् एतः सामगायन्नास्ते हा वुहा वुहा वो अहमन्नमहमन्नमहमन्नम् अहमन्नादोऽहमन्नादोऽहमन्नादः अहग्श्लोककृदहग्श्लोककृदहग्श्लोककृतो
अहमस्मि प्रथमचारुतास्यां पूर्वं देवेभ्यो अमृतस्य नाभायि यो मो ददाति स हि देवमावाहम् अहमन्नमन्नमदन्तमाद्मि अहं विश्वं भुवनमभ्यभवाम् सुवर्णज्योतिः य एवं वेद युत्युपनिषत् ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः शान्तिः शान्तिः।